శ్రీమాత్రే నమోకపంచతకం మందస్మితకంలోని నలభై ఒకటో శ్లోకం నుండి యాభయో శ్లోకం వరకు మానగ్రంథిధున్రభసాత్ ఆస్వాద్యమాన పూర్ణిమాహిమకరే కామాక్షితే తత్క్షణం ఆలోక్యస్మిత ముహురి మా उन्मीलनम् जग्मुषीम् चेतश्रीलयते च कोरचरितम् चन्द्रार्धचूडामणेः कामाक्षिस्मितमञ्जरीम् तव भजे यस्यास्त्विषामङ्कुरान् आपीनस्तनपानलालसतया निःशङ्कमङ्केशयः ऊर्ध्वम् वीक्ष्य विकर्षति प्रसृमरान् उद्दामया शुण्डया सूनुस्तेऽभि सशङ्कया शुकुहना दन्तावलग्रामणीः गाढाश्लेषविमर्दसम्भ्रमवशात् उद्दाममुक्ता गुणा प्रालम्बे कुचकुम्भयोर्विगलिते दक्षद्विषो वक्षसि या सख्येन प्रचुरया भासा तदीयाम् दशा सा मे खेलतु कामकोटिहृदये सान्द्रस्मिताम् शुच्छटा मन्दारे तव मन्धरस्मितरुचाम् मात्सर्यमालोक्यते कामाक्षि स्मरशासने च नियतम् रागोदयो लक्ष्यते चान्द्रीषु द्युतिमञ्जरेषु च महा दोषाङ्कुरो दृश्यते शुद्धानां कथमे दृशी गिरिसुते शुद्धा दशा कथ्यताम् पीयूषम् खलु पीयते सुरजनैः दुग्धाम्बुधिर्मध्यते माहेशैश्च जटा कलापनिकलैः मन्दाकिनी नह्यते शीतांशुः परिभूयते च तमसा तस्मादने तादृशी कामाक्षि स्मितमञ्जरी वैदग्ध्यमुल्लङ्घते आशङ्के तव मन्दः सलहरीम् अन्यादृशीं चन्द्रिकाम् एकाम्रेषकुटुम्बिनि प्रतिपदम् यस्याः प्रभासङ्गमे वक्षोजाम्बुरुहेन ते रहयतः काञ्चिद्दशाम् कौट्मलीम् शनकैः आलम्बते फुल्लताम् आस्तीर्णाधर कान्तिपल्लवचये पातम् मुहुर् जग्मुषी कामद्रोहिणी मांसलस्मरा शरज्ज्वालावलिर्व्यञ्जती निन्दन्ति घनसारहारवलय ज्योत्स्नामृणालानि ते कामाक्षिस्मितचातुरी विरहिनी विरहिणी रीतिम् जगाहेतराम् सूर्यालोकविधौ विकासमधिकम् यान्ति हरन्ति तमः सन्दोहम् नमतां निजस्मरणतो दोषाकरद्वेषिणी निर्यान्ती वदनारविन्दकुहरान् निर्धूतजाड्या नृणाम् श्रीकामाक्षि तव स्मितद्युतिमयी चित्रीयते चन्द्रिका कुण्ठी कुर्युरमी कुबोधघटनाम् अस्मन्मनोमाधिनी श्रीकामाक्षि शिवङ्करास्तव शिवे श्रीमन्दहासाङ्कुराः न्ति निरन्तरं तरुणि वा स्तम्बेरमग्रामणि कुम्भद्वन्द्वबिडम्बिनिस्तनतटे मुक्ताकुधाडम्बरम् प्रेखन्तः शरदम्बुदा इव शनैः प्रेमानि प्रेरिता मज्जन्तो मदनारिकण्ठसुषमा सिंधौ मुहुर्मंधर श्रीकावस्तांशुनिक्याय्रिय नीलाधर नैपुणीं तत इतो निर्मिद्रय त्यंजसा